నారాయణీయం దశకం 77 సైరేంద్రియాస్తదనుచిరం స్మరాతురాయాः యాతో భూసులలితముద్ధవేన సార్ధం ఆవాసం త్వదుపగమోత్సవం సదైవ ధ్యాయంత్యా प्रतिदिनवाससज्जिकायाः उपगते त्वयि पूर्णमनोरथां प्रमदसम्भ्रमकं प्रपयोधरां विविधमाननमाददतीं मुदा रहसि तां रमयाञ्च कृशे सुखं पृष्टावरं पुनरसा ववृणोद्वराकी भूयस्त्वया सुरतमेव निशान्तरेषु सायुज्यमस्त्विति वदेत्मुदयेव कामं सामीप्यमस्त्विनिशमेत्यपि नाब्रवीत् किम् ततो भवान् देव निशासु कासु चिन्मृगीदृशं तां निभृतं विनोदयन् अदादुपश्लोक इति श्रुतं सुतं स नारदात् सात्वततन्त्रविद्बभौ अक्रूरमन्दिरमिथोत बलोद्भवाभ्याम् अभ्यर्चितो बहुनुतो मुदितेन तेन एनं विसृज्य विपिनागतपाण्डवेय वृत्तं विवेदित तथा धृतराष्ट्रचेष्टाम् विघाता जामातु परमसुहृदो भोजनृपतेः जरासन्धेरन्धत्या नवदिरुषान्देथ मधुरां रथाद्यैर्योर्लब्धैः कतिपयबलस्त्वं बलयुतः त्रयोविंशत्यक्षौहिणी तदुपनीतं समहृताः बद्धं बलादत बलेन बलोत्तरं त्वं भूयो बलोद्यमरसेन मुमोचितैनं निःशेषदिग्जय समाहृत विश्वसैन्यात् कोऽन्यस्ततो हि बलपौरुषवां सदानीं भग्नसलग्नहृदयोऽपि नृपैः प्रणुन्नो युद्धं त्वया व्यतीतषोडशकृत एवम् अक्षौहिणी शिव शिवास जगन्थ विष्णो सम्भूय सैकनकवति 300 तदानीम् अष्टादशेस्य समरे पेयुषित्वं दृष्ट्वा पुरोधयवनं यवनत्रिकोट्या त्वष्ट्रा विधाप्य परमासु पयोधि मध्ये तत्राथ योगबलतः स्वजनाननैषीः पद्भ्यां त्वं पद्ममाली चकितैव पुरा निर्गतो धावमानो म्लेच्छे सेनानुयातो वदसुकृतविहीनेन शैलेन्यलैषीः सुप्तेनाङ्ग्राह्यतेन धृतमत मुचकुन्देन भस्मीकृतेऽस्मिन् भूपायास्मै गुहान्ते सुललितवपुषा तस्तिषे भक्तिभाजे ऐक्ष्वाकोऽहं विरक्तोऽस्म्यखिल नृपसुखे त्वत्प्रसादैककाङ्क्षी हा देवेति स्तुवन्तं वरविततिश्रुतं निःस्पृहं वीक्ष्य हृष्यन् मुक्तेस्तुल्याञ्च भक्तिं दुतसकलमलां मोक्षमप्यासु दत्त्वा कार्यं हिंसा विशुद्ध्यै तप इति च तथा प्रार्थ लोकप्रतीत्यै तदनु मधुरां गत्वा हत्वा च मूं यमुनाहृताम् मगधपतिना मार्गे सैन्यैः पुरेव निवारितः चरमविजयं दर्पायास्मै प्रदाय पलायितो जलधिनगरीं यातो वातालयेश्वर पाहि माम् गोविन्द गोविन्द।